ॐ भूरन्नमग्नये पृथिव्यै स्वाहा, भुवोऽन्नं वायवेऽन्तरिक्षाय स्वाहा, सुवरन्नमादित्याय दिवे स्वाहा, भूर्भुवः सुवरं चन्द्रमसे दिग्भ्यः स्वाहा, नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवरं नमो भूरग्नये पृथिव्यै स्वाहा, भुवो वायवेऽन्तरिक्षाय स्वाहा, सुवरादित्याय दिवे स्वाहा, भूर्भुवः सुवश्चन्द्रमसे दिग्भ्यः स्वाहा, नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवरग्न ॐ भूरग्नये च पृथिव्यै च महते च स्वाहा, भुवो वायवेऽन्तरिक्षाय च महते च स्वाहा, सुवरादित्याय च दिवे च महते च स्वाहा, भूर्भुवः सुवश्चन्द्रमसे च नक्षत्रेभ्यश्च दिग्भ्यश्च महते च स्वाहा, नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवरं महरोम् पाहि नो अग्न एनसे स्वाहा, पाहि नो विश्ववेदसे स्वाहा, यज्ञं पाहि विभावसु स्वाहा, सर्वं पाहि श्रुतक्रतो स्वाहा, पाहि नो अग्न एकया, पाह्युदद्वितीयया, पाह्यूर्जं तृतीयया, पाहि गीर्भिश्च तसुभिर्वसो स्वाहा। यश्छन्दसा वृषभो विश्वरूपश्छन्दोभ्यश्छन्दायुस्याविवेश स चागुंशिक्यः पुरो वाचोपनिषदिन्द्रो ज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधा पितृभ्यो भूर्भुवः सुवः चन्द ॐ नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयिता भूयात् सङ्कर्णयो श्रुतं माच्योध्वं ममामुष्य ॐ ऋतं तपः सत्यं तपः श्रुतं तपः शान्तं तपोधमस्तपस्तमस्तपोदानन्तपो यज्ञं तपो भूर्भुवः सुवर्ब्रह्मैतदुपास्यैतत्तपः। यथा वृक्षस्य सम्पुष्मितस्य दूराद्गन्धो वा त्येवं पुण्यस्य कर्मणो दूराद्गन्धो वाति यतः सिधारान् कर्तेव हिता मवक्रामे यद्युवे युवे हवा विद्मयिष्यामि कर्तं पतिष्यामीत्येवममृतादात्मानं जिगुप्सेत्।